हिरण्यवर्णाभरणीं सुवर्णावदस्तजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुभगामिनीं यस्यामरण्यं विन्देयं रामस्वं पुरुषानहम् अस्य पूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपभये श्रीमां देवी सुतां कामसोद्भुतामरण्यप्राकारामार्द्राञ्जलन्तीं तप्तां तृपयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियं चन्द्रां प्रभासां नतजाचलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणम् अहं प्रपद्ये अलक्ष्मीरमेणतां त्वां वणे आदित्यवर्णे तव ज्योतिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तव जानदन्तु मायान्द्रायाश्वया लक्ष्मीः उपैतु मां देवसखा कीर्तिश्चामणिना सह राधुर्भूतोऽसि राष्ट्रेऽस्मिन् कीर्तिमिद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां विमोद मे गृहात् गन्धद्वारां दुरादरसां नित्यपुष्टां करीष्णीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियं मनसः काममाकूतिं वाचा सत्यमसीमहीं पशूनामुपमन्यस्य मयि श्रीः श्रियतां सः कर्दमेन प्रजाभूता मयि शम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि जिगले तव वसुमे गृहे देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिः पिङ्गलां पदमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यामरण्यं गावो दास्यो स्वान् विन्देयं पुरुषाणां या शुचि प्रयतो भूत्वा जूयदाज्जामन्वहम् सूक्तं पञ्चदशं च श्रीकामः सततं जपेत महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् हिरण्यवर्णाभरणीं सुवर्णावदस्तजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुभगामिनीं यस्यामरण्यं विन्देयं रामस्वं पुरुषानहम् अस्य पूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपभये श्रीमां देवी सुतां कामसो